दशकं 36 परशुरामावतारः सान्द्रारागम्। अत्रेः पुत्रतया पुरा त्वम् अनसूयायां हि दत्ताभिधो। अत्रेः पुत्रतया पुरा त्वम् अनसूयायां हि दत्ताभिधो। जातः शिष्यनिबन्धतन्त्रितमनाः स्वस्तश्चरन् कान्तया। जातः शिष्यनिबन्धतन्त्रितमनाः स्वस्तश्चरन् कान्तया। दृष्टो भक्ततमेन हेहय महीपालेन तस्मै वरान्। दृष्टो भक्ततमेन हेहय महीपालेन तस्मै वरान्। अष्टैश्वर्यमुखान् प्रदाय ददित स्वेनैव चान्ते वदम्। अष्टैश्वर्यमुखान् प्रदाय ददित स्वेनैव चान्ते वदम्। अत्रे पुत्रदया पुरत्वमनसूयायां हि दत्ताभिधो। जातः शिष्यनिबन्धतन्त्रितमनाः स्वस्तश्चरन् कान्तया। दृष्टो भक्ततमेन हेहय महीपालेन तस्मै वरान्। अष्टैश्वर्यमुखान् प्रदाय ददित स्वेनैव चान्ते वदम्। सत्यं कर्तुमतार्जुनस्य च वरं तच्छक्तिमात्रानथम्। सत्यं कर्तुमतार्जुनस्य च वरं तच्छक्तिमात्रानथम्। ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमोर्भरम्। ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमोर्भरम्। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे। रामो नाम तदात्मजेषु वरजः पित्रोरदाः सम्मतम्। रामो नाम तदात्मजेषु अवरजः पित्रोरदाः सम्मतम्। सत्यं कर्तुमदार्जुनस्य च वरं तच्छक्तिमात्रानथम्। ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमोर्भरम्। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे। रामो नाम तदात्मजेषु अवरजः पित्रोरदाः सम्मतम्। लब्धाम्नाय गणश्चतुर्दश वयाः गन्धर्वराजे मनाक्। लब्धाम्नाय गणश्चतुर्दश वयाः गन्धर्वराजे मनाक्। आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया। आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया। ताताज्ञातिकसोदरैर्सममिमां चित्वाथ शान्तात् पितुः। ताताज्ञातिकसोदरैः सममिमां चित्वाथ शान्तात् पितुः। तेषां जीवनयोगमापितवरं माता च ते धात्वरान्। तेषां जीवनयोगमापितवरं माता च ते धात्वरान्। लब्धाम्नाय गणश्चतुर्दश वयाः गन्धर्वराजे मनाक्। आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया। ताताज्ञातिकसोदरैः सममिमां चित्वाथ शान्तात् पितुः। तेषां जीवनयोगमापितवरं माता च ते धात्वरान्। पित्रा मातृमुदेस्तवा हृदवियद्धेनोर्निजादाश्रमात्। पित्रा मातृमुदेस्तवा हृदवियद्धेनोर्निजादाश्रमात्। प्रस्थायात भृगोर्गिरा हिमगिरौ आराध्य गौरीपतिम्। प्रस्थायात भृगोर्गिरा हिमगिरौ आराध्य गौरीपतिम्।
लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदी महास्त्राधिकं लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदी महास्त्राधिकं प्राप्तो मित्रमदाकृतव्रणमुनिं प्राप्यागमस्वाश्रमं प्राप्तो मित्रमदाकृतव्रणमुनिं प्राप्यागमस्वाश्रमं पित्रा मातृमुदेस्तवाहृतवियद्देनोर्निजादाश्रमात् प्रस्थायात भृगोर्गिरा हिमगिरौ आराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदी महास्त्राधिकं प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आकेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः आकेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुदिया तेनापि रुन्दन्मुनि गां क्रेतुं सचिवं न्ययुङ्क्तकुदिया तेनापि रुन्दन्मुनि प्राणक्षेप सरोषगोहतचमूचक्रेण वत्सो हृतः प्राणक्षेप सरोष गोहतचमूचक्रेण वत्सो हृतः आकेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुदिया तेनाभिरुन्दन्मुनि प्राणक्षेप सरोषगोहतचमूचक्रेण वत्सो हृतः शुक्रो जीवित तातवाक्यचलित क्रोधोत शक्या समं शुक्रो जीवित तातवाक्यचलित क्रोधोत शक्या समं बिभ्रद्यात महादरोपनिहितं चापं कुठारं शरान् बिभ्रद्यात महोदरोपनिहितं चापं कुठारं शरान् आरूढः सहवाह यन्त्रुकरतं माहिष्मतीं माविशन् आरूढः सहवाह यन्त्रुकरतं माहिष्मतीं माविशन् वाग्भिर्वत्सम् अदाशुषि क्षितिपतौ सम्प्रास्तुधाः शङ्करं वाग्भिर्वत्सम् अदाशुषि क्षितिपदौ सम्प्रास्तुधाः शङ्करं शुक्रोज्जीविततातवाक्यचलितक्रोधोत शक्या समं बिभ्रत्यात महोदरोपनिहितं चापं कुठारं शरान् आरूढः सहवाहयन्त्रुकरतं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुधाः शङ्करम् पुत्राणामयुतेन सप्तदशभिः चाक्षौहिणीभिर्महा पुत्राणामयुतेन सप्तदशभिः च अक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवगैः व्याजृम्भिता योधनः सेनानीभिरनेकमित्रनिवगैः व्याजृम्भिता योधनः सद्यत्वत्ककुटारबाणविदलन् निःशेषसैन्योत्करो सद्यत्वत्ककुटारबाणविदलन् निःशेषसैन्योत्करो भीतिप्रधृतनष्टशिष्टतनयः त्वामापतद्देहयः भीतिप्रधृतनष्टशिष्टतनयः त्वामापतद्देहयः पुत्राणामयुतेन सप्तदशभिश्च अक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवहैः व्याजृम्भिता योधनः सद्यत्वत्ककुटारबाणविदलन् निःशेषसैन्योत्करो
भीतिप्रधृतनष्टशिष्टदन्तनयः त्वामापतद्देहयः लीलावारितनर्मदाजलवलत् लङ्केशगर्वापः लीलावारितनर्मदाजलवलत् लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुग्धबहुशस्त्रास्त्रं निरुन्दन्नमुं श्रीमद्बाहुसहस्रमुग्धबहुशस्त्रास्त्रं निरुन्दन्नमुं चक्रे त्वय्यत वैष्णवेऽपि विपले बुद्ध्वा हरिं त्वां मुधा चक्रे त्वय्यत वैष्णवेऽपि विपले बुद्ध्वा हरिं त्वां मुधा ध्यायन्तं चित्तसर्वदोषमवधीः शोकात् परं ते पदं ध्यायन्तं चित्तसर्वदोषमवधीः शोकात् परं ते पदं लीलावारितनर्मदाजलवलत् लङ्केश गर्वापः श्रीमद्बाहुसहस्रमुग्धबहुशस्त्रास्त्रं निरुन्दन्नमुं चक्रे त्वय्यत वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुधा ध्यायन्तं चित्तसर्वदोषमवधीः शोकात् परं ते पदम् भूयोमर्षित हेहयात्मजगणैः ताते हते रेणुकां भूयोमर्षित हेहयात्मजगणैः ताते हते रेणुकाम् आज्ञानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् आज्ञानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरतायुतस्त्वमकृता विप्रद्रुहक्षत्रियान् ध्यानानीतरतायुतस्त्वमकृता विप्रद्रुहक्षत्रियान् दिक्चक्रेषु कुटारयन् विशिखयन् निक्षत्रियं मेदिनीं दिक्चक्रेषु कुटारयन् विशिखयन् निश्चत्रियां मेदिनीं भूयोमर्षितहेहयात्मजगणैः ताते हते रेणुकाम् आज्ञानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरतायुतस्त्वमकृता विप्रद्रुहक्षत्रियान् दिक्चक्रेषु कुटारयन् विशिखयन् निश्चत्रियां मेदिनीं तातोज्जीवनगृन्नृपालककुलं त्रिसप्तकृत्वोजयन् तातोज्जीवनकृन्नृपालककुलं त्रिसप्तकृत्वोजयन् सन्तर्प्यात समन्तपञ्चकमहा रक्तह्रदौके पितॄन् सन्तर्प्यात समन्तपञ्चक महारक्तह्रदौके पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निहनिष्यतीति समितो युद्धात् कुमारैर्भवान् कृष्णो मुं निहनिष्यतीति समितो युद्धात् कुमारैर्भवान् तातोज्जीवनकृन्नृपालककुलं त्रिसप्तकृत्वोजयन् सन्तर्प्यात समन्तपञ्चकमहारक्तह्रदौगे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निहनिष्यतीति समितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्र भूभृतितपस्तन्वन् पुनर्मज्जितां न्यस्यास्त्राणि महेन्द्र भूभृतितपस्तन्वन् पुनर्मज्जितां गोकर्णावधिसागरेण धरणीं दृष्ट्वार्तितस्तापसैः गोकर्णावधिसागरेण धरणीं दृष्ट्वार्तितस्तापसैः ध्याते श्वास धृतानलास्त्रचकितं
सिन्धुं स्रुवक्षेपणात् ध्याते श्वास धृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृत केरलो भृगुपते वातेश संरक्ष माम् उत्सार्योद्धृत केरलो भृगुपते वातेश संरक्ष माम् न्यस्यास्त्राणि महेन्द्रभूभृति तपस्तन्वन् पुनर्मज्जितां गोकर्णावधि सागरेण धरणीं दृष्ट्वार्तितस्तापसैः ध्याते श्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम्. श्रीहरये नमः.